गुस्तागुश्चक्रे वायव्यान् अरण्यान् ग्राम्य शये तस्मात् यज्ञ सर्वहुतः रजः सामानि यज्ञिरे छन्दागुंसयज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्व अजायन्त एके चोभया कृतः गावो हरिकिर तस्मात् तस्मात् जाता अजावयः गोरोदस्यद्वैस्यः पद्यागं सूत्र अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणा वायुरजायत नाभ्यादि दन्तरिक्षो शीर्ष्णोऽर्जौ समवर्तत तस्याम्बोमिस्तोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन् यदास्ते दाता पुरस्तात् यमुनाचहार चक्रः प्रविद्वान् प्रतिदस्त्रः तमेवं विद्वान् मृतयः भवति नान्यः पन्था अयानानि विद्यते यज्ञेन यज्ञमयन्त देवाः तानि धर्माणि प्रथमान्यासन् देहागमन् पूर्वे साध्यासन्ति देवाः आद्यः सम्बोधः पृथिवीरदाश्च विश्वकर्मणः समवर्ततादे तस्य त्वस्यामिदलद्रूपमेते तत्पुरुषस्य विश्वमादलनमग्रे वेदाहमेदं पुरुषौ महान्तौ आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् मृतयः नान्यः पन्था विद्यते जनाय ॐ प्रजापतिश्चरदिगर्भे अन्तः अचार्यमानो बहुधा विजायते तस्य धीरा परिजानं त्रिजानं मरीचीणां परमेष्यन्ति वेदतः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये रजं ब्राह्मं जनयन्तः देवाग्र तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् श्रीवेङ्कटेश गोविन्द भक्तवत्सला गोविन्द भागवतप्रिय गोविन्द गोविन्द हरि गोविन्द गोकुलनन्दन गोविन्द गोविन्द हरि गोविन्द गोकुलनन्दन गोविन्द गणेशाय नमः गणेशाय नमः श्री गणेशाय नमः गणेशाय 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 नमः श्री गणेशाय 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 नमः आदिशक्ति प्रियतनया गजप्रदना आदिशक्ति प्रियतनया गजप्रदना जगमुलके वेपुवय शान्तवदना वक्रतुण्ड हेरम्ब विघ्नहरणा शरवण भव सहोदरा पापनाशना शरवण भव सहोदरा पापनाशना जगदम्ब जनिंచిన జ్ఞాననాయక జగదంబ జనించిన జ్ఞాననాయక
జగమంతా నీవేనయ్యా కుండల సుముఖ సిద్ధి బుద్ధి నాయక అంబాకరయ చింతలనే తీర్చేటి స్వామి నీవయా చింతలనే తీర్చేటి స్వామి నీవయా విఘ్నముల మదమణిచే అగ్రసేవిత విఘ్నముల మదమణిచే అగ్రసేవిత విజయములే చేకూర్చే సకల సన్నుత విజ్ఞానము నందించే వేద పూజిత వేడుకున్న వరము నీరు పావన చరిత వేడుకున్న వరము నీరు పావన చరిత శ్రీ గణేశాయ నమః గణేశాయ నమః శ్రీ గణేశాయ నమః గణేశాయ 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 నమః ఆదిశక్తి ప్రియతనయా గజ ప్రదన జగముదకి